जय जय श्री सुदर्शना इति श्री यतिराज सप्ततिः स्टेप 3 श्रीमान् वेंकटनाथार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि कमप्याद्यं गुरुं वन्दे कमलागृहमेधिनम् कमप्याद्यं गुरुं वन्दे कमलागृहमेधिनम् कमप्याद्यं गुरुं वन्दे कमलागृहमेधिनम् प्रवक्ता छन्दसां वक्ता पञ्चरात्रस्य यस्वयम् प्रवक्ता छन्दसां वक्ता पञ्चरात्रस्य यस्वयम् प्रवक्ता छन्दसां वक्ता पञ्चरात्रस्य यस्वयम् सह धर्मचरीं शौरेः सम्मन्त्रितजगद्धिताम् सह धर्मचरीं शौरेः सम्मन्त्रितजगद्धिताम् सह धर्मचरीं शौरेः सम्मन्त्रितजगद्धिताम् अनुग्रहमयीं वन्दे नित्यमज्ञातनिग्रहाम् अनुग्रहमयीं वन्दे नित्यमज्ञातनिग्रहाम् अनुग्रहमयीं वन्दे नित्यमज्ञातनिग्रहाम् वन्दे वैकुण्ठसेनान्यं देवं सूत्रवतीसखम् वन्दे वैकुण्ठसेनान्यं देवं सूत्रवतीसखम् वन्दे वैकुण्ठसेनान्यं देवं सूत्रवतीसखम् यद्वेत्र शिखरस्पन्दे विश्वमेतद्व्यवस्थितम् यद्वेत्र शिखरस्पन्दे विश्वमेतद्व्यवस्थितम् यद्वेत्र शिखरस्पन्दे विश्वमेतद्व्यवस्थितम् यस्य सारस्वतं श्रोतो वकुलामोदवासितम् यस्य सारस्वतं श्रोतो वकुलामोदवासितम् यस्य सारस्वतं श्रोतो वकुलामोदवासितम् श्रुतीनां विश्रमायालं शठारिं तमुपास्महे श्रुतीनां विश्रमायालं शठारिं तमुपास्महे श्रुतीनां विश्रमायालं शठारिं तमुपास्महे नाथेन मुनिना तेन भवेयं नाथवानहम् नाथेन मुनिना तेन भवेयं नाथवानहम् नाथेन मुनिना तेन भवेयं नाथवानहम् यस्य नैगमिकं तत्त्वं हस्तामलकतां गतम् यस्य नैगमिकं तत्त्वं हस्तामलकतां गतम् यस्य नैगमिकं तत्त्वं हस्तामलकतां गतम् नमस्याम्यरविन्दाक्षं नाथभावे व्यवस्थितम् नमस्याम्यरविन्दाक्षं नाथभावे व्यवस्थितम् नमस्याम्यरविन्दाक्षं नाथभावे व्यवस्थितम् शुद्धसत्त्वमयं शौरेः अवतारमिवापरम् शुद्धसत्त्वमयं शौरेः अवतारमिवापरम् शुद्धसत्त्वमयं शौरेः अवतारमिवापरम् अनुज्झितक्षमायोगम् अपुण्यजनबाधकम् अनुज्झितक्षमायोगम् अपुण्यजनबाधकम् अनुज्झितक्षमायोगम् अपुण्यजनबाधकम् अस्पृष्टमदरागं तं रामं तुर्यमुपास्महे अस्पृष्टमदरागं तं रामं तुर्यमुपास्महे अस्पृष्टमदरागं तं रामं तुर्यमुपास्महे विगाहे यामुनं तीर्थं साधुवृन्दावने स्थितम् विगाहे यामुनं तीर्थं साधुवृन्दावने स्थितम् विगाहे यामुनं तीर्थं साधुवृन्दावने स्थितम् निरस्तजिह्मः स्पर्शे यत्र कृष्णः कृतादरः निरस्तजिह्मः स्पर्शे यत्र कृष्णः कृतादरः निरस्तजिह्मः स्पर्शे यत्र कृष्णः कृतादरः दयानिघ्नं यतीन्द्रस्य देशिकं पूर्णमाश्रये दयानिघ्नं यतीन्द्रस्य देशिकं पूर्णमाश्रये दयानिघ्नं यतीन्द्रस्य देशिकं पूर्णमाश्रये येन विश्वसृजो विष्णोः अपूर्यतमनोरथः
येन विश्वसृजो विष्णोः अपूर्यत मनोरथः येन विश्वसृजो विष्णोः अपूर्यत मनोरथः प्रणामं लक्ष्मणमुनिः प्रतिगृह्णातु मामकम् प्रणामं लक्ष्मणमुनिः प्रतिगृह्णातु मामकम् प्रणामं लक्ष्मणमुनिः प्रतिगृह्णातु मामकम् प्रसादयति यत्सूक्तिः स्वाधीनपतिकां श्रुतिम् प्रसादयति यत्सूक्तिः स्वाधीनपतिकां श्रुतिम् प्रसादयति यत्सूक्तिः स्वाधीनपतिकां श्रुतिम् उपवीतिनम् ऊर्ध्वपुण्ड्रवन्तं त्रिजगत्पुण्यफलं त्रिदण्डहस्तम् उपवीतिनम् ऊर्ध्वपुण्ड्रवन्तं त्रिजगत्पुण्यफलं त्रिदण्डहस्तम् उपवीतिनम् ऊर्ध्वपुण्ड्रवन्तं त्रिजगत्पुण्यफलं त्रिदण्डहस्तम् शरणागतसार्थवाहमीडे शिखया शेखरिणं पतिं यतीनाम् शरणागतसार्थवाहमीडे शिखया शेखरिणं पतिं यतीनाम् शरणागतसार्थवाहमीडे शिखया शेखरिणं पतिं यतीनाम् प्रथयन्विमतेषु तीक्ष्णभावं प्रभुरस्मत्परिरक्षणे यतीन्द्रः प्रथयन्विमतेषु तीक्ष्णभावं प्रभुरस्मत्परिरक्षणे यतीन्द्रः प्रथयन्विमतेषु तीक्ष्णभावं प्रभुरस्मत्परिरक्षणे यतीन्द्रः अपृथक् प्रतिपन्नयन्मयत्वैः ववृधे पञ्चभिरायुधैर्मुरारेः अपृथक् प्रतिपन्नयन्मयत्वैः ववृधे पञ्चभिरायुधैर्मुरारेः अपृथक् प्रतिपन्नयन्मयत्वैः ववृधे पञ्चभिरायुधैर्मुरारेः शमितोदयशङ्करादिगर्वः स्वबलादुद्धृतयादवप्रकाशः शमितोदयशङ्करादिगर्वः स्वबलादुद्धृतयादवप्रकाशः शमितोदयशङ्करादिगर्वः स्वबलादुद्धृतयादवप्रकाशः अवरोपितवान् श्रुतेरपार्थान् ननु रामावरजः स एष भूयः अवरोपितवान् श्रुतेरपार्थान् ननु रामावरजः स एष भूयः अवरोपितवान् श्रुतेरपार्थान् ननु रामावरजः स एष भूयः अबहुश्रुतसम्भवं श्रुतीनां जरतीनाम् अयथा यथ प्रचारम् अबहुश्रुतसम्भवं श्रुतीनां जरतीनाम् अयथा यथ प्रचारम् अबहुश्रुतसम्भवं श्रुतीनां जरतीनाम् अयथा यथ प्रचारम् विनिवर्तयितुं यतीश्वरोक्तिः विदधेता स्थिरनीतिपञ्जरस्थाः विनिवर्तयितुं यतीश्वरोक्तिः विदधेता स्थिरनीतिपञ्जरस्थाः विनिवर्तयितुं यतीश्वरोक्तिः विदधेता स्थिरनीतिपञ्जरस्थाः अमुना तपनातिशायि भूम्ना यतिराजेन निबद्धनायकश्रीः अमुना तपनातिशायि भूम्ना यतिराजेन निबद्धनायकश्रीः अमुना तपनातिशायि भूम्ना यतिराजेन निबद्धनायकश्रीः महती गुरुपङ्क्तिहारयष्टिः विबुधानां हृदयङ्गमा विभाति महती गुरुपङ्क्तिहारयष्टिः विबुधानां हृदयङ्गमा विभाति महती गुरुपङ्क्तिहारयष्टिः विबुधानां हृदयङ्गमा विभाति अलूनपक्षस्य यतिक्षमाभृतः विभाति वंशे हरितत्वमक्षतम् अलूनपक्षस्य यतिक्षमाभृतः विभाति वंशे हरितत्वमक्षतम् अलूनपक्षस्य यतिक्षमाभृतः विभाति वंशे हरितत्वमक्षतम् यदुद्भवाः शुद्धसुवृत्तशीतलाः भवन्ति मुक्तावलिभूषणं भुवः यदुद्भवाः शुद्धसुवृत्तशीतलाः भवन्ति मुक्तावलिभूषणं भुवः यदुद्भवाः शुद्धसुवृत्तशीतलाः भवन्ति मुक्तावलिभूषणं भुवः
अनपाय विष्णुपद संश्रयं भजे कलया कयापि कलयाप्यनुज्झितम् अनपाय विष्णुपद संश्रयं भजे कलया कयापि कलयाप्यनुज्झितम् अनपाय विष्णुपद संश्रयं भजे कलया कयापि कलयाप्यनुज्झितम् अकलङ्कयोगमजडाशयोदितम् यतिराजचन्द्रमुपरागदूरगम् अकलङ्कयोगमजडाशयोदितम् यतिराजचन्द्रमुपरागदूरगम् अकलङ्कयोगमजडाशयोदितम् यतिराजचन्द्रमुपरागदूरगम् अभिगम्य सम्यगनघाः सुमेधसः यतिचक्रवर्तिपदपद्मपत्तनम् अभिगम्य सम्यगनघाः सुमेधसः यतिचक्रवर्तिपदपद्मपत्तनम् अभिगम्य सम्यगनघाः सुमेधसः यतिचक्रवर्तिपदपद्मपत्तनम् हरिभक्तदास्य रसिकाः परस्परम् क्रयविक्रयार्हदशया समिन्धते हरिभक्तदास्य रसिकाः परस्परम् क्रयविक्रयार्हदशया समिन्धते हरिभक्तदास्य रसिकाः परस्परम् क्रयविक्रयार्हदशया समिन्धते परुषातिवाद परिवाद पैशुन प्रभृति प्रभूत पतनीय पंकिला परुषातिवाद परिवाद पैशुन प्रभृति प्रभूत पतनीय पंकिला परुषातिवाद परिवाद पैशुन प्रभृति प्रभूत पतनीय पंकिला स्वदते ममाद्य सुभगा सरस्वती यतिराजकीर्ति कतकैर्विशोधिता स्वदते ममाद्य सुभगा सरस्वती यतिराजकीर्ति कतकैर्विशोधिता स्वदते ममाद्य सुभगा सरस्वती यतिराजकीर्ति कतकैर्विशोधिता अनुकल्पभूतमुरभित्पदं सताम् अजहत्त्रिवर्गमपवर्गवैभवम् अनुकल्पभूतमुरभित्पदं सताम् अजहत्त्रिवर्गमपवर्गवैभवम् अनुकल्पभूतमुरभित्पदं सताम् अजहत्त्रिवर्गमपवर्गवैभवम् चलचित्तवृत्तिविनिवर्तनौषधं शरणं यतीन्द्रचरणं वृणीमहे चलचित्तवृत्तिविनिवर्तनौषधं शरणं यतीन्द्रचरणं वृणीमहे चलचित्तवृत्तिविनिवर्तनौषधं शरणं यतीन्द्रचरणं वृणीमहे श्वसितावधूतपरवादिवैभवाः निगमान्तनीतिजलधे स्थलस्पृशः श्वसितावधूतपरवादिवैभवाः निगमान्तनीतिजलधे स्थलस्पृशः श्वसितावधूतपरवादिवैभवाः निगमान्तनीतिजलधे स्थलस्पृशः प्रतिपादयन्ति गतिमापवर्गिकीं यतिसार्वभौमपदसात्कृताशयाः प्रतिपादयन्ति गतिमापवर्गिकीं यतिसार्वभौमपदसात्कृताशयाः प्रतिपादयन्ति गतिमापवर्गिकीं यतिसार्वभौमपदसात्कृताशयाः मूले निविश्य महतां निगमद्रुमाणां मुष्णन् प्रतारकभयं धृतनैकदण्डः मूले निविश्य महतां निगमद्रुमाणां मुष्णन् प्रतारकभयं धृतनैकदण्डः मूले निविश्य महतां निगमद्रुमाणां मुष्णन् प्रतारकभयं धृतनैकदण्डः रङ्गेश भक्तजनमानसराजहंसः रामानुजः शरणमस्तु मुनिस्वयं नः रङ्गेश भक्तजनमानसराजहंसः रामानुजः शरणमस्तु मुनिस्वयं नः रङ्गेश भक्तजनमानसराजहंसः रामानुजः शरणमस्तु मुनिस्वयं नः सन्मन्त्रवित्क्षिपति संयमिनां नरेन्द्रः संसारजिह्ममुखैः समुपस्थितं नः सन्मन्त्रवित्क्षिपति संयमिनां नरेन्द्रः संसारजिह्ममुखैः समुपस्थितं नः सन्मन्त्रवित्क्षिपति संयमिनां नरेन्द्रः संसारजिह्ममुखैः समुपस्थितं नः विश्वक्ततं विषयलोभविषं निजाभिः गाढानुभावगरुडध्वजभावनाभिः विश्वक्ततं विषयलोभविषं निजाभिः
गाढानुभावगरुडध्वजभावनाभिः विश्वक्ततं विषयलोभविषं निजाभिः गाढानुभावगरुडध्वजभावनाभिः नाथः स एष यमिनां नखरश्मिजालैः अन्तर्निलीनमपनीयतमो मदीयम् नाथः स एष यमिनां नखरश्मिजालैः अन्तर्निलीनमपनीयतमो मदीयम् नाथः स एष यमिनां नखरश्मिजालैः अन्तर्निलीनमपनीयतमो मदीयम् विज्ञानचित्रमनघं लिखतीव चित्ते व्याख्यानकेलिरसिकेन कराम्बुजेन विज्ञानचित्रमनघं लिखतीव चित्ते व्याख्यानकेलिरसिकेन कराम्बुजेन विज्ञानचित्रमनघं लिखतीव चित्ते व्याख्यानकेलिरसिकेन कराम्बुजेन उद्गृह्णतीम् उपनिषत्सु निगूढमर्थं चित्ते निवेशयितुमल्पधियां स्वयं नः उद्गृह्णतीम् उपनिषत्सु निगूढमर्थं चित्ते निवेशयितुमल्पधियां स्वयं नः उद्गृह्णतीम् उपनिषत्सु निगूढमर्थं चित्ते निवेशयितुमल्पधियां स्वयं नः पश्येम लक्ष्मणमुनेः प्रतिपन्नहस्ताम् उन्निद्रपद्मसुभगामुपदेशमुद्राम् पश्येम लक्ष्मणमुनेः प्रतिपन्नहस्ताम् उन्निद्रपद्मसुभगामुपदेशमुद्राम् पश्येम लक्ष्मणमुनेः प्रतिपन्नहस्ताम् उन्निद्रपद्मसुभगामुपदेशमुद्राम् आकर्षणानि निगमान्तसरस्वतीनाम् उच्चाटनानि बहिरन्तरुपप्लवानाम् आकर्षणानि निगमान्तसरस्वतीनाम् उच्चाटनानि बहिरन्तरुपप्लवानाम् आकर्षणानि निगमान्तसरस्वतीनाम् उच्चाटनानि बहिरन्तरुपप्लवानाम् पथ्यानि घोरभवसञ्ज्वरपीडितानां हृद्यानि भान्ति यतिराजमुनेर्वचांसि पथ्यानि घोरभवसञ्ज्वरपीडितानां हृद्यानि भान्ति यतिराजमुनेर्वचांसि पथ्यानि घोरभवसञ्ज्वरपीडितानां हृद्यानि भान्ति यतिराजमुनेर्वचांसि शीतस्वभावसुभगानुभवः शिखावान् दोषावमर्दनियतोन्नतिरोषधीशः शीतस्वभावसुभगानुभवः शिखावान् दोषावमर्दनियतोन्नतिरोषधीशः शीतस्वभावसुभगानुभवः शिखावान् दोषावमर्दनियतोन्नतिरोषधीशः तापानुबन्धशमनस्तपनः प्रजानां रामानुजो जयति संवलितत्रिधामा तापानुबन्धशमनस्तपनः प्रजानां रामानुजो जयति संवलितत्रिधामा तापानुबन्धशमनस्तपनः प्रजानां रामानुजो जयति संवलितत्रिधामा जयति सकलविद्यावाहिनी जन्मशैलः जनिपथपरिवृत्तिश्रान्तविश्रान्तिशाखी जयति सकलविद्यावाहिनी जन्मशैलः जनिपथपरिवृत्तिश्रान्तविश्रान्तिशाखी जयति सकलविद्यावाहिनी जन्मशैलः जनिपथपरिवृत्तिश्रान्तविश्रान्तिशाखी निखिलकुमतिमाया शर्वरी बालसूर्यः निगमजलधिवेला पूर्णचन्द्रो यतीन्द्रः निखिलकुमतिमाया शर्वरी बालसूर्यः निगमजलधिवेला पूर्णचन्द्रो यतीन्द्रः निखिलकुमतिमाया शर्वरी बालसूर्यः निगमजलधिवेला पूर्णचन्द्रो यतीन्द्रः मुनिबहुमतसारामुक्तिनिःश्रेणिकेयं सहृदयहृदयाणां शाश्वतीदिष्टसिद्धिः मुनिबहुमतसारामुक्तिनिःश्रेणिकेयं सहृदयहृदयाणां शाश्वतीदिष्टसिद्धिः मुनिबहुमतसारामुक्तिनिःश्रेणिकेयं सहृदयहृदयाणां शाश्वतीदिष्टसिद्धिः शमितदुरितगन्धा संयमीन्द्रस्य सूक्तिः परिचितगहनानः प्रश्नवीतप्रसादम्
शमितदुरितगन्धा संयमीन्द्रस्य सूक्तिः परिचितगहनानः प्रश्नुवीतप्रसादम् शमितदुरितगन्धा संयमीन्द्रस्य सूक्तिः परिचितगहनानः प्रश्नुवीतप्रसादम् भवमरुपरिखिन्नस्फीतपानीयसिन्धुः दुरितरहितजिह्वा दुग्धकुल्या भवमरुपरिखिन्नस्फीतपानीयसिन्धुः दुरितरहितजिह्वा दुग्धकुल्या भवमरुपरिखिन्नस्फीतपानीयसिन्धुः दुरितरहितजिह्वा दुग्धकुल्या श्रुतिनयनसनाभिः शोभते लक्ष्मणोक्तिः नरकमथनसेवास्वादनाडिन्धमानः श्रुतिनयनसनाभिः शोभते लक्ष्मणोक्तिः नरकमथनसेवास्वादनाडिन्धमानः श्रुतिनयनसनाभिः शोभते लक्ष्मणोक्तिः नरकमथनसेवास्वादनाडिन्धमानः हरिपदमकरन्दस्यन्दिनः संश्रितानाम् अनुगतबहुशाखास्तापमुन्मूलयन्ति हरिपदमकरन्दस्यन्दिनः संश्रितानाम् अनुगतबहुशाखास्तापमुन्मूलयन्ति हरिपदमकरन्दस्यन्दिनः संश्रितानाम् अनुगतबहुशाखास्तापमुन्मूलयन्ति शमितदुरितगन्धा संयमीन्द्रप्रबन्धाः कथकजनमनीषा कल्पनाकल्पवृक्षाः शमितदुरितगन्धा संयमीन्द्रप्रबन्धाः कथकजनमनीषा कल्पनाकल्पवृक्षाः शमितदुरितगन्धा संयमीन्द्रप्रबन्धाः कथकजनमनीषा कल्पनाकल्पवृक्षाः नानाभूतैर्जगति समयैर्नर्मलीलां विधित्सोः अन्त्यं वर्णं प्रथयति विभोरादिमव्यूहभेदे नानाभूतैर्जगति समयैर्नर्मलीलां विधित्सोः अन्त्यं वर्णं प्रथयति विभोरादिमव्यूहभेदे नानाभूतैर्जगति समयैर्नर्मलीलां विधित्सोः अन्त्यं वर्णं प्रथयति विभोरादिमव्यूहभेदे विश्वं त्रातुं विषयनियतं व्यञ्जितानुग्रहः सन् विश्वक्सेनो यतिपतिरभूद्वेत्र सारस्त्रिदण्डः विश्वं त्रातुं विषयनियतं व्यञ्जितानुग्रहः सन् विश्वक्सेनो यतिपतिरभूद्वेत्र सारस्त्रिदण्डः विश्वं त्रातुं विषयनियतं व्यञ्जितानुग्रहः सन् विश्वक्सेनो यतिपतिरभूद्वेत्र सारस्त्रिदण्डः लक्ष्यं बुद्धेरसिकरसनालास्य लीलानिदानं शुद्धास्वादं किमपि जगति श्रोत्रदिव्यौषधं नः लक्ष्यं बुद्धेरसिकरसनालास्य लीलानिदानं शुद्धास्वादं किमपि जगति श्रोत्रदिव्यौषधं नः लक्ष्यं बुद्धेरसिकरसनालास्य लीलानिदानं शुद्धास्वादं किमपि जगति श्रोत्रदिव्यौषधं नः लक्ष्यालक्ष्यैः सितजलधिवद्भाति तात्पर्यरत्नैः लक्ष्मीकान्तस्फटिकमुकुरो लक्ष्मणार्योपदेशः लक्ष्यालक्ष्यैः सितजलधिवद्भाति तात्पर्यरत्नैः लक्ष्मीकान्तस्फटिकमुकुरो लक्ष्मणार्योपदेशः लक्ष्यालक्ष्यैः सितजलधिवद्भाति तात्पर्यरत्नैः लक्ष्मीकान्तस्फटिकमुकुरो लक्ष्मणार्योपदेशः स्थितिमवधीरयन्त्यतिमनोरथसिद्धिमतीं यतिपतिसम्प्रदायनिरपायधनोपचिताः स्थितिमवधीरयन्त्यतिमनोरथसिद्धिमतीं यतिपतिसम्प्रदायनिरपायधनोपचिताः स्थितिमवधीरयन्त्यतिमनोरथसिद्धिमतीं यतिपतिसम्प्रदायनिरपायधनोपचिताः मधुकरमौलिदघ्नमददन्तुरदन्तिघटा करटकटाहवायि घनशीकरशीभरिताम् मधुकरमौलिदघ्नमददन्तुरदन्तिघटा करटकटाहवायि घनशीकरशीभरिताम् मधुकरमौलिदघ्नमददन्तुरदन्तिघटा करटकटाहवायि घनशीकरशीभरिताम्
निरुपधिरङ्गवृत्तिरसिकान् अभिताण्डवयन् निगमविमर्शकेलिरसिकैर्निभृतैर्विधृतः निरुपधिरङ्गवृत्तिरसिकान् अभिताण्डवयन् निगमविमर्शकेलिरसिकैर्निभृतैर्विधृतः निरुपधिरङ्गवृत्तिरसिकान् अभिताण्डवयन् निगमविमर्शकेलिरसिकैर्निभृतैर्विधृतः गुणपरिणद्धसूक्तिदृढकोणविघट्टनया रटति दिशामुखेषु यतिराजयशः पटः गुणपरिणद्धसूक्तिदृढकोणविघट्टनया रटति दिशामुखेषु यतिराजयशः पटः गुणपरिणद्धसूक्तिदृढकोणविघट्टनया रटति दिशामुखेषु यतिराजयशः पटः इदं प्रथमसम्भवत्कुमतिजालकूलङ्कषाः मृषामतविषानलज्ज्वलितजीवजीवातवः इदं प्रथमसम्भवत्कुमतिजालकूलङ्कषाः मृषामतविषानलज्ज्वलितजीवजीवातवः इदं प्रथमसम्भवत्कुमतिजालकूलङ्कषाः मृषामतविषानलज्ज्वलितजीवजीवातवः क्षरन्त्यमृतमक्षरं यति पुरन्दरस्योक्तयः चिरन्तनसरस्वती चिकुरबन्धसैरन्ध्रिकाः क्षरन्त्यमृतमक्षरं यति पुरन्दरस्योक्तयः चिरन्तनसरस्वती चिकुरबन्धसैरन्ध्रिकाः क्षरन्त्यमृतमक्षरं यति पुरन्दरस्योक्तयः चिरन्तनसरस्वती चिकुरबन्धसैरन्ध्रिकाः सुधाशनसुदुर्ग्रहश्रुतिसमष्टिमुष्टिन्धयः कथाहमसौगतान् कपटसौगतान् खण्डयन् सुधाशनसुदुर्ग्रहश्रुतिसमष्टिमुष्टिन्धयः कथाहमसौगतान् कपटसौगतान् खण्डयन् सुधाशनसुदुर्ग्रहश्रुतिसमष्टिमुष्टिन्धयः कथाहमसौगतान् कपटसौगतान् खण्डयन् मुनिर्मनसि लक्ष्मणो मुदमुदञ्जयत्यञ्जसा मुकुन्दगुणमौक्तिकप्रकरशुक्तिभिः सूक्तिभिः मुनिर्मनसि लक्ष्मणो मुदमुदञ्जयत्यञ्जसा मुकुन्दगुणमौक्तिकप्रकरशुक्तिभिः सूक्तिभिः मुनिर्मनसि लक्ष्मणो मुदमुदञ्जयत्यञ्जसा मुकुन्दगुणमौक्तिकप्रकरशुक्तिभिः सूक्तिभिः कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः। वादित्विपशिरोभङ्गपञ्चाननपराक्रमः श्रीमान् वेङ्कटनाथार्यः चिरं विजयतां भुवि। श्रीमते निगमान्तमहादेशिकाय नमः।